जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् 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 जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं
प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुम संकाशं काश्यपेयं महद्युतिं
तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम्
जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्राणतोऽस्मि दिवाकरम्